శ్రీ హయగ్రీవస్తోత్రం. శ్రీమాన్ వెంకటనాథార్యః కవితార్కికకేసరీ వేదాంతాచార్యవర్యో మే సన్నిధత్తాం సదా హృది. జ్ఞానానందమయం దేవం నిర్మలస్ఫటికాకృతిం ఆధారం సర్వవిద్యానాం హయగ్రీవముపాస్మహే. స్వతః సిద్ధం శుద్ధస్ఫటికమణిబుభ్రత్ प्रतिभटं सुधासध्रीचीभिः द्युतिभिरवदातत्त्रिभुवनम् अनन्तैस्त्रय्यन्तैरनुविहितहेशाहलहलं हताशेषावद्यं हयवदनमीडीमहिमहः समाहारः साम्नां प्रतिपदमृचां धामयजुषां लयः प्रत्योहानां लहरिविततिद्बोधजलधेः कथादर्पक्षुभ्यत् कथककुलकोलाहलभवं हरत्वन्तद्वान्तं हयवदनहेशाहलहलः प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञादृष्टेरञ्जनः श्रीरपूर्वा वक्त्री वेदान् भातुमेवाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः विशुद्धविज्ञानघनस्वरूपं विज्ञानविश्राणनबद्धदीक्षं दयानिधिं देहभृतां शरण्यं देवं हयग्रीवमहं प्रपद्ये. अपौरुषैरपि वाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टपारां स्तुवन्नहं मुग्ध इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः. दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासनधर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः. मन्दो भविष्यन्नियतं विरिञ्चो वाचां निधे वञ्चितभागधेयः दैत्यापनीतान्दयैव भूयोऽपि अध्यापयिष्यो निगमान्न चेत्त्वं वितर्कडोलां व्यवधूय सत्त्वे बृहस्पतिं वर्तयसे यतस्त्वं. तेनैव देवा त्रिदशेश्वराणाम् अस्पृष्टडोलायितमाधिराज्यम् अग्नौ समिद्धार्चिषि सप्ततन्तोः आतस्थिवान् मन्त्रमयं शरीरम् अखण्डसारैर्हविषां प्रदानैः आप्यायनं व्योम सदा विधत्से. यन्मूलमीदृक्प्रतिभाति तत्त्वं यामूलमाम्नाय महाद्रुमाणां तत्त्वेन जानन्ति विशुद्धसत्त्वाः तामक्षरामक्षरमातृकान्ते अव्याकृतव्याकृतवानसि त्वं. नामानि रूपाणि च यानि पूर्वं शंसन्ति तेषां चरमां प्रतिष्ठां वागीश्वरत्वां त्वदुपज्ञवाचः. मुग्धेन्दुनिष्यन्दविलोभनीयां मूर्तिं तवानन्दसुधाप्रसूतिं विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः. मनोगतं पश्यति यः सदा त्वां मनीषिणां मानसराजहंसं स्वयं पुरोभावविवादभाजः किं कुर्वते तस्य गिरो यथार्हम्. अपि क्षणार्धं कलयन्ति ये त्वाम् आप्लावयन्तं विशदैमयोखैः वाचां प्रवाहैरनिवारितैस्ते मन्दाकिनीं मन्दयितुं क्षमन्ते. स्वामिन् भवद्ध्यानसुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दतुमङ्कुरन्तं स्वामिन् प्रति चाहृदयेन धन्याः त्वद्ध्यानचन्द्रोदयवर्धमानम् आमान्तमानन्दपयोधिमन्तः पयोभिरक्ष्णां परिवाहयन्ति स्वैरानुभावः त्वदधीनभावाः समृद्धवीर्यां त्वदनुग्रहेण विपश्चितो नाथ तरन्ति मायां वैहारिकीं मोहनपिञ्छिकान्ते प्राङ्निर्मितानां तपसां विपाकाः
प्रत्यग्रनिःश्रेयससम्पदो मे समेधिशीरन्तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्ध्यन्यलिपिक्रमाणां सुरेन्द्रचूडापदलालितानां त्वदङ्घ्रिराजीवरजः कणानां भूयान् प्रसादो मयि नाथ भूयात् परिस्फुरन्नूपुरचित्रभानु प्रकाशनिर्धूततमोऽनुषङ्गां पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीवविभातसन्ध्यां त्वत्किङ्करालङ्करणोचितानां त्वयैव कल्पान्तरपालितानां मञ्जुप्रणादं मणिनूपुरं ते मञ्जूषिकां वेदगिरां प्रतीमः सञ्चिन्तयामि प्रतिभादशास्त्रान् सन्धुक्षयन्तं समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभं व्याख्यानमुद्रां मधुरं करन्ते चित्ते करोमि स्फुरिताक्षमालं सव्येतरं नाथकरं त्वदीयाम् ज्ञानामृतोदञ्चनलालसानां लीलाघटीयन्त्रमिवाश्रितानां प्रबोधसिन्धोररुणैः प्रकाशैः प्रवालसङ्घातविवोद्वहन्तं विभावये देव सपुस्तकं ते वामं करं दक्षिणमाश्रितानां तमांसि भित्त्वा विशदैर्मयूखैः सम्प्रीणयन्तं विदुषश्चकोरान् निशामये त्वां नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तं दिशन्तु मे देव सदा त्वदीया दयातरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुं विशेषवित्पारिषुदेषु नाथ विदग्धगोष्ठी समराङ्गणेषु जिगीषुतो मे कवितार्किकेन्द्रान् जिह्वाग्रसिंहासनमभ्युपेयाः त्वां चिन्तयन् त्वन्मयतां प्रपन्नः त्वामुद्गृणन् शब्दमयेन धाम्ना स्वामिन् समाजेषु समेधिशीय स्वच्छन्दवादाहवबद्धशूरः नानाविधानामगतिः कलानां न चापि तीर्थेषु कृतावतारः ध्रुवं तवानाथ परिग्रहाय नवं नवं पात्रमहं दयायाः अकम्पनीयान्व्यपनीतिभेदैः अलङ्कृशीरन् हृदयं मदीयं शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि संयञ्चि तव प्रसादात् व्याख्यामुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः व्याख्यामुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः वागर्थसिद्धिहेतोः पठत हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेतां वागर्थसिद्धिहेतोः पठत हयग्रीवसंस्तुतिं भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेतां कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।